शरणागत पर अब हूँ कृपा कर। जय यदुनंदन यशोदानंदन, जय यदुनंदन यशोदा। हरि ओम ओम पया पृथिव्यां पयो खदीपयो दिव्यन्तरिक्षे पयोदाः पयस्वतीः पृथः सन्तु मह्यं मा ॐ भूर्भुवस्सुः श्री भगवती सां सदाशिवाय नमः। पयस्नानं समर्पयामि। पयस्नानान्तिः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं दधिस्नानं ॐ दधिक्रावणमकारिकं कृष्णो मुखाकृतप्रणायगुङ्खितारिखता ॐ भूर्भुवस्सुः श्री भगवती सां सदाशिवाय नमः। स्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। हरि ओम। तदनन्तरं घृतस्नानं ॐ भूर्भुवस्सुः श्री भगवती सां सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं मधुस्नानं ॐ मधुवातार्ताते मधुक्षरन्ति सिन्धवा माध्विना सन्तु गदेः मधुनक्तमुतो ससो मधुमतपार्थगुं रज मध्योरस्तु नः पिता ॐ भूर्भुवस्सुः श्री भगवते सां सदाशिवाय नमः। मधुस्नानं समर्पयामि। श्री भगवते सां सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं शर्करास्नानं ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ भूर्भुवस्सुः श्री भगवते सां सदाशिवाय नमः। शर्करास्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं पञ्चामृतस्नानं ॐ पञ्चनद्यः सरस्वतीमपियन्ति सस्रोतसा सरस्वती तु पञ्चदासो देशे भवत्सरिता ॐ भूर्भुवस्सुः श्री भगवते सां सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे यमुने शिवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यतां श्री श्याम सदाशिवार्पणमस्तु। ॐ विष्णुर्विष्णुर्विष्णु हरिर्हरिर्हरि ॐ नमः परमात्मने श्रीपुराणपुरुषोत्तमस्य विष्णोराज्ञा प्रवर्तमानस्याद्य श्रीब्रह्मणोनि द्वितीय प्रार्धे श्री श्वेतवाराह कल्पे देवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे कल्प्रथम चरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते देशान्तर्गते पुण्यक्षेत्रे ऋषिकेश क्षेत्रे तपोवने आनन्दधामे आनन्देश्वर महादेव मन्दिरे मासानां मासोत्तमे मासे अमुकमासे पौषमासे कृष्णपक्षे षष्ठ्यां तिथौ मंगलवासरे अमुक नक्षत्रे अमुक योगे अमुक करणे अमुक राशि स्थिते श्री सूर्ये अमुक राशि स्थिते चंद्र भौम बुध गुरु शुक्र शनि एवं ग्रहागुण विशेषण विशिष्टायां सुपुण्यतिथौ मम यजमानः स्वस्ति श्रीमान् श्री गर्ग गोत्रोत्पन्नः श्री बलराम अग्रवालः गोविंदपुर निवासिनः जन्मदिवसस्य शुभ अवसरे आयु आरोग्य ऐश्वर्यादि वृद्ध्यर्थं तथा च सर्वमंगलकामना हेतवे आदौ गुरुपूजनं तदनंतर भगवान् आनंदेश्वर शिवलिंगोपरुद्राभिषेकं तदनंतर गोपूजन संकल्पं च अहं करिष्ये। ॐ जज्जाग्रतो दूरमुदेति देवं तदुषुतस्य तथैवेति दूरंगमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु संकल्पसिद्धिरस्तु विष्णवे नमः। ॐ केशवाय नमः नारायणाय नमः ॐ माधवाय नमः पुनः गोविन्दाय नमः। प्रक्षालनम् ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ॐ भूर्भुवस्सुः श्री सद्गुरुवे नमः। ध्याये ध्यानं समर्पयामि। चरणकमलोपाध्याय सम्पूज्य सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। चन्दनं विलेपयामि। त्वां गन्धर्वागणत्वां इन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजा विमानचमानमुच्यता। ॐ भूर्भुवस्सुः श्री गुरुवे नमः। चन्दनानुलेपनं समर्पयामि। चन्दनानुलेपनान्ते अक्षतां समर्पयामि। श्री सद्गुरुवे नमः। अक्षतान्ते पुष्पाणि समर्पयामि। श्री सद्गुरुदेवाय नमो नमः। पुष्पाणि समर्पयामि। धूपं आग्रहापयामि। प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनपूर्वकं नैवेद्यं नाद्य आसीदन्तरिक्षं शेष्णोऽहो समावर्ततापद्यहं भूमिशास्त्रोत्राथा लोकान् अकल्पयन्ना नैवेद्यान्ते आत्मेन्द्रं समर्पयामि। तदनन्तरम् आराधिक्यं कारेतः चन्द्रमा मनुष्यो जातः सूर्यो जाता श्रोत्रादाश्च प्राणशमुखादग्निर्जाता कदलीकरु शम्भूतं कर्पूरं प्रदीपितम् आराधिक्यम् अहं कुर्वे पश्यमि वरदो भः। ॐ भूर्भुवस्सुः श्री गुरुवे नमः। आराधिक्यं स्वामी आराधिक्यं ते। प्रार्थना कारेतः ओम हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो सद्गुरु प्रचोदयात्। ओम गुरु सद्गुरुवे नमः। प्रार्थना पूर्वक नमस्कारान् समर्पयामि। तदनन्तरं नमस्करोमि। बोलो सद्गुरुदेव भगवान की जय हो। हरि ओम केशवाय नारायण माधवाय नमः। गोविंदाय नमः। प्रक्षालन मायादेशं लक्ष्मी पापानां शुद्धि सदा संप्रजना सर्वसज्जातां त्वां नतात्मा परिपालय देवी विश्वं गावमे अगिता सन्तु गावमे सन्तु कृष्णा गावमे सन्तु गवां मध्ये वसाम्यहं गोभ्यो नमः। ध्याये ध्यानं समर्पयामि। पाद्यादि संपूज्या सर्वोपचारार्थे गन्धाक्षपत्रपुष्पाणि समर्पयामि। गन्धं विलेपयामि। त्वां गन्धवाग्नं त्वां त्वां बृहस्पतिः त्वामोखदे सोमो राजा विदुहानक्षमानमुक्ताकं गोभ्यो नमः। अक्षतान् समर्पयामि। अक्षतान्ते पुष्पाणि समर्पयामि। गोभ्यो नमः। पुष्पाणि समर्पयामि। धूपं नागापयं पृथक् दीपं दर्शयामि। हस्तप्रक्षालनपूर्वकं नैवेद्यं तदनन्तरम् अखण्डितफलं समर्पयामि। याः फलिनीतफलापुष्पायाः पुत्रिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगुं गतः। ॐ भूर्भुवस्वागं गोभ्यो नमः। अखण्डितफलान् समर्पयामि। अखण्डितफलान्ते हस्तप्रक्षालनपूर्वकम् आरातिक्यं कुर्यातः। ॐ चन्द्रमा मनसो जातः सूर्यो अजायत श्रोत्रावायुशप्राणशङ्खादग्निर्जायत कदलीगर्भसम्भूतं कर्पूरं तु प्रतीतम् आरातिक्यम् अहं कुर्वे तस्य मे वरदो भागो गोभ्यो नमः। आरातिक्यं समर्पयामि। दिव्यारातिक्यान्ते आत्मनीयं जलं समर्पयामि। तदनन्तरं प्रार्थना कार्येतः। हरिः ओं मा मातरा सर्वभूतानां गावा सर्वसुखप्रदा बुद्धिं नाकाङ्क्षां पुंसां नित्यं कार्या प्रदक्षिणा गोभ्यो नमः। प्रार्थना पूर्वकं नमस्कारान् समर्पयामि। बोलो गौ माता की जय। सद्गुरुदेव भगवान की जय। गंगे मैया की जय। ओम नमः पार्वती।